अथ श्री महादेवस्तुतिः। देवा ऊचुः। नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय विशाम्पते ईश्वराय भगघ्नाय नमस्त्वन्धकघातिने। नीलग्रीवाय भीमाय वेधसां पतये नमः। कुमारशत्रुविघ्नाय कुमारजननाय च। विलोहिताय धूम्राय धराय क्रथनाय च नित्यं नीलशिखण्डाय शूलिने दिव्यशालिने। उर्गाय सुनेत्राय हिरण्यवसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। वृषध्वजाय चण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमोऽस्तु दिव्यसेव्याय प्रभवे सर्वसम्पदाम्। अभिगम्याय काम्याय सव्यापाराय सर्वदा भक्तानुकम्पिने तुभ्यं दिश मे जन्मनो गतिम्। इति श्री मत्स्यपुराणे ब्रह्मादिदेवकृत महादेवस्तुतिः। अथ श्री महामृत्युञ्जयस्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकसद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महेश पंचरत्न स्तोत्रम्। प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं। प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वरपादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसिरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाक्षणाढ्यं। प्रातः स्मरामि परमेश्वरपुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागं। प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां। श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते। आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्। इति श्री मत्स्यशंकराचार्यकृतं महेश्वर पंचरत्न स्तोत्रम्। नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यमुग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय विशाम्पते ईश्वराय भगघ्नाय नमस्त्वन्धकघातिने नीलग्रीवाय भीमाय वेधसां पतये नमः कुमारशत्रुविघ्नाय कुमारजननाय च विलोहिताय धूम्राय धराय क्रथनाय च नित्यं नीलशिखण्डाय शूलिने दिव्यशालिने उर्गाय सुनेत्राय हिरण्यवसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय चण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमोऽस्तु दिव्यसेव्याय प्रभवे सर्वसम्पदाम् अभिगम्याय काम्याय सव्यापाराय सर्वदा भक्तानुकम्पिने तुभ्यं दिश मे जन्मनो गतिम्। इति श्री मत्स्यपुराणे ब्रह्मादिदेवकृत महादेवस्तुतिः। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं। पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महेश पंचरत्न स्तोत्रम्। प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं। प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वरपादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसिरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाक्षणाढ्यं। प्रातः स्मरामि परमेश्वरपुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागं। प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां। श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते। आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्। इति श्री मत्स्यशङ्कराचार्यकृतं महेश्वर पञ्चरत्नस्तोत्रम्। नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यमुग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय विशाम्पते ईश्वराय भगघ्नाय नमस्त्वन्धकघातिने। नीलग्रीवाय भीमाय वेधसां पतये नमः। कुमारशत्रुविघ्नाय कुमारजननाय च। विलोहिताय धूम्राय धराय क्रथनाय च नित्यं नीलशिखण्डाय शूलिने दिव्यशालिने। उर्गाय सुनेत्राय हिरण्यवसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। वृषध्वजाय चण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमोऽस्तु दिव्यसेव्याय प्रभवे सर्वसम्पदाम्। अभिगम्याय काम्याय सव्यापाराय सर्वदा भक्तानुकम्पिने तुभ्यं दिश मे जन्मनो गतिम्। इति श्री मत्स्यपुराणे ब्रह्मादिदेवकृत महादेवस्तुतिः। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं। किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमीश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महेश पंचरत्न स्तोत्रम्। प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं। प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वरपादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसिरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाक्षणाढ्यं। प्रातः स्मरामि परमेश्वरपुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागं। प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं। गोकोटिदानफलदं स्मरणेन पुंसां। श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते। आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्। इति श्री मत्स्यशङ्कराचार्यकृतं महेश्वर पञ्चरत्नस्तोत्रम्। नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्य उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय विशाम्पते ईश्वराय भगघ्नाय नमस्त्वन्धकघातिने। नीलग्रीवाय भीमाय वेधसां पतये नमः। कुमारशत्रुविघ्नाय कुमारजननाय च। विलोहिताय धूम्राय धराय क्रथनाय च नित्यं नीलशिखण्डाय शूलिने दिव्यशालिने। उर्गाय सुनेत्राय हिरण्यवसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। वृषध्वजाय चण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमोऽस्तु दिव्यसेव्याय प्रभवे सर्वसम्पदाम्। अभिगम्याय काम्याय सव्यापाराय सर्वदा भक्तानुकम्पिने तुभ्यं दिश मे जन्मनो गतिम्। इति श्री मत्स्यपुराणे ब्रह्मादिदेवकृत महादेवस्तुतिः। अथ श्री महामृत्युञ्जयस्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं। कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकसद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महेश पंचरत्न स्तोत्रम्। प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं। प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वरपादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसिरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाक्षणाढ्यं। प्रातः स्मरामि परमेश्वरपुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागं। प्रातः स्मरामि परमेश्वरपुण्यनाम। श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां। श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्। इति श्री मत्स्यशंकराचार्यकृतं महेश्वर पञ्चरत्नस्तोत्रम्। नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यमुग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय विशाम्पते ईश्वराय भगघ्नाय नमस्त्वन्धकघातिने। नीलग्रीवाय भीमाय वेधसां पतये नमः। कुमारशत्रुविघ्नाय कुमारजननाय च। विलोहिताय धूम्राय धराय क्रथनाय च। नित्यं नीलशिखण्डाय शूलिने दिव्यशालिने। उर्गाय सुनेत्राय हिरण्यवसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। वृषध्वजाय चण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमोऽस्तु दिव्यसेव्याय प्रभवे सर्वसम्पदाम्। अभिगम्याय काम्याय सव्यापाराय सर्वदा भक्तानुकम्पिने तुभ्यं दिश मे जन्मनो गतिम्। इति श्री मत्स्यपुराणे ब्रह्मादिदेवकृत महादेवस्तुतिः। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महेश पंचरत्न स्तोत्रम्। प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं। प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वरपादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसिरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाक्षणाढ्यं। प्रातः स्मरामि परमेश्वरपुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं। कात्यायनी तनुविभूषितवामभागम्। प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुम्। संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसाम्। श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते। आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्। इति श्री मत्स्यशङ्कराचार्यकृतं महेश्वर पञ्चरत्नस्तोत्रम्। नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यमुग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय विशाम्पते ईश्वराय भगघ्नाय नमस्त्वन्धकघातिने। नीलग्रीवाय भीमाय वेधसां पतये नमः। कुमारशत्रुविघ्नाय कुमारजननाय च। विलोहिताय धूम्राय धराय क्रथनाय च नित्यं नीलशिखण्डाय शूलिने दिव्यशालिने। उर्गाय सुनेत्राय हिरण्यवसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। वृषध्वजाय चण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमोऽस्तु दिव्यसेव्याय प्रभवे सर्वसम्पदाम्। अभिगम्याय काम्याय सव्यापाराय सर्वदा भक्तानुकम्पिने तुभ्यं दिश मे जन्मनो गतिम्। इति श्री मत्स्यपुराणे ब्रह्मादिदेवकृत महादेवस्तुतिः। अथ श्री महामृत्युञ्जय स्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महेश पंचरत्न स्तोत्रम्। प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं। प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वरपादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसिरुहपूजनीयं पद्माङ्कुशध्वजसरोरुहलाक्षनाढ्यं। प्रातः स्मरामि परमेश्वरपुण्यमूर्तिं। कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं कात्यायनेतनुविभूषितवामभागं प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां। श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्। इति श्री मत्स्यशङ्कराचार्यकृतं महेश्वर पञ्चरत्नस्तोत्रम्। नमो भवाय सर्वाय रुद्राय वरदाय च पशूनां पतये नित्यमुग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय विशाम्पते ईश्वराय भगघ्नाय नमस्त्वन्धकघातिने। नीलग्रीवाय भीमाय वेधसां पतये नमः कुमारशत्रुविघ्नाय कुमारजननाय च विलोहिताय धूम्राय धराय क्रथनाय च नित्यं नीलशिखण्डाय शूलिने दिव्यशालिने उर्गाय सुनेत्राय हिरण्यवसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च वृषध्वजाय चण्डाय जटिने ब्रह्मचारिणे तप्यमानाय सलिले ब्रह्मण्यायाजिताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमोऽस्तु दिव्यसेव्याय प्रभवे सर्वसम्पदाम्। अभिगम्याय काम्याय सव्यापाराय सर्वदा भक्तानुकम्पिने तुभ्यं दिश मे जन्मनो गतिम्। इति श्री मत्स्यपुराणे ब्रह्मादिदेवकृत महादेवस्तुतिः। अथ श्री महामृत्युञ्जयस्तोत्रम्। ॐ नमः शिवाय। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। प्रलयस्थितिकर्तार आदिकर्तारमेश्वरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यः पदगामिनं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुगरोगतां नमामि शिरसा देवं किं नु मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नु मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगैः पीडितं कर्मबन्धने। तावकस्सद्गतः प्राण स्वचित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यामनं जपे। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री महेश पंचरत्न स्तोत्रम्। प्रातः स्मरामि परमेश्वरवक्त्रपद्मं फालाक्षिकीलपरिशोषितपञ्चबाणं भस्मत्रिपुण्ड्ररचितं फणिकुण्डलाढ्यं कुन्देन्दुचन्दनसुधारसमन्दहासं। प्रातर्भजामि परमेश्वरबाहुदण्डान् खट्वाङ्गशूलहरिणाहि पिनाकयुक्तान् गौरीकपोलकुचरञ्जितपत्ररेखान् सौवर्णकङ्कणमणिद्युतिभासमानान्। प्रातर्नमामि परमेश्वरपादपद्मं पद्मोद्भवामरमुनीन्द्रमनोनिवासं पद्माक्षनेत्रसरसिरुहपूजनीयं। पद्माङ्कुशध्वजसरोरुहलाक्षनाढ्यं प्रातः स्मरामि परमेश्वरपुण्यमूर्तिं कर्पूरकुन्दधवलं गजचर्मचेलं गङ्गाधरं घनकपर्दिविभासमानं कात्यायनीतनुविभूषितवामभागं प्रातः स्मरामि परमेश्वरपुण्यनाम श्रेयःप्रदं सकलदुःखविनाशहेतुं संसारतापशमनं कलिकल्मषघ्नं गोकोटिदानफलदं स्मरणेन पुंसां। श्रीपञ्चरत्नानि महेश्वरस्य भक्त्या पठेद्यः प्रयतः प्रभाते आयुष्यमारोग्यमनेकभोगान् प्राप्नोति कैवल्यपदं दुरापम्। इति श्री मत्स्यशंकराचार्यकृतं महेश्वर पंचरत्न स्तोत्रम्।